श्रीगुरुभ्यो नमः। हरिः ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं ह्रीङ्कारमूर्तये नमः। श्रीमद्देवी भागवत महापुराण மூலபாராயணம் ஸ்கந்தம் 3 அத்தியாயம் 19 சுதர்சனன் ஸ்வயம்வரத்திற்கு போதல். ओं नमश्चण्डिकायै व्यासोवाच भर्त्रा सा विहिता बालां पुत्रीं कृत्वाङ्गसंस्थिताम् उवाच वचनं श्लक्ष्णं क्षमावास्य शुचिस्मितां किं वृता सुतति त्वं हि विप्रियं मम भाषसे पिता ते दुःखमाप्नोति वाक्येनानेन सुवृते सुदर्शनो अतिदुर्भाग्यो राज्यभ्रष्टो निराश्रयः फलकोशविहीनश्च परित्यक्तस्तु बान्धवैः मात्रा सह वनं प्राप्तः फलमूलाशनकृशः न ते योग्यो वरोऽयं वै वनवासी च दुर्भगः। राजपुत्रा कृतप्रज्ञा रूपवन्तः सुसम्मताः तवार्हा पुत्री सन्ध्यन्ये राजशिन्नशरलङ्कृताः प्रतास्या वर्धते कान्तः स राज्यं कौसलेषु वै करोति रूपसम्पन्नः सर्वलक्षणसंयुतः अन्यच्च कारणं शुभ्रू शृणुयच्च मया श्रुतं युधाचित् सततं तस्य वतः कामोऽस्ति भूमिपः दौहित्रस्थापितस्तेन राज्ये कृत्वातिशङ्करं वीरसेन नृपं हत्वा सम्मन्त्रय सचिवैः सह भारद्वाजाश्रमं प्राप्तं हन्तु काम सुदर्शनं मुनिना वारितः पश्चात् जगाम निजमन्दिरं शशिकलोवाच मातर्ममेप्सितः कामं वनस्थोऽपि नृपात्मजः शार्याति वचनेनैव सुकन्या च पतिव्रता सेवनं च यथा प्राप्य पतिशुश्रूषणे रता पतिशुश्रूषणं स्त्रीणां स्वर्गतं मोक्षतं तथा अकैथैव कृतं नूनं सुखदं भवति स्त्रियाः भगवत्या समादिष्टं स्वप्ने वरमनुत्तमं तमृतेऽहं कथं चान्यं सम्प्रश्रयामि नृपात्मजं मच्चित्तपित्तौ लिखितो भगवत्या सुदर्शनः तं विहाय प्रियं कान्तं करिष्येऽहं न चापरं व्यासोवाच प्रत्यातिष्ठादवैदर्भी तया बहुनिदर्शनैः भर्तारं सर्वमाचष्ट पुत्रयोक्तं वचनं वृषं विवाहस्य दिनार्धर्वा गाप्तं श्रुतसमन्वितं द्विजं शशिकला तत्र प्रेषयामास सत्वरं यथा न वेदमेतातः तथा गच्छ सुदर्शनम्। भारद्वाजाश्रमे ब्रूहि मद्वाक्यतरसा विभो पित्रा मे सम्पृतः कामं मदर्थेन स्वयंवरः आगमिष्यन्ति राजानो फलयुक्ता ह्यग्नेकषः मया त्वं वैवृतश्चित्ते सर्वथा प्रीतिपूर्वकं भगवत्या समातिष्ठः स्वप्ने मम सुरोपम विषमद्विहुता सेवा प्रपतामि प्रतीपिते वरये त्वद्धृते नान्यं पितृभ्यां प्रेरितापि वा मनसा कर्मणा वाचा संवृतस्त्वं मया वरः भगवत्या प्रसादेन शर्मा वाभ्यां भविष्यति आगन्तव्यं त्वयात्रैव दैवं कृत्वा परं बलं यदधीनं जगत्सर्वं वर्तते सचराचरं भगवत्या यदातिष्ठं न तन्मिथ्या भविष्यति यद्वशे देवता सर्वा वर्तन्ते शङ्करादयः वक्तव्योऽसौ त्वया ब्रह्मन्नेकान्ते वै नृपात्मजः यथा भवति मे कार्यं तत्कर्तव्यं त्वया नघ इत्युक्त्वा दक्षिणां दत्त्वा मुनिर्व्यापारितस्तया गत्वा सर्वं निवेद्याशु तत्र प्रत्यागतो द्विजः सुदर्शनस्तु तज्ज्ञात्वा निश्चयं गमने तदा चकार मुनिना तेन प्रेरितः परमादरात् व्यासोवाच गमना योद्यतं पुत्रं तमुवाच मनोरमा वेपमानाति दुःखार्ता जातत्रासा श्रुलोचना कुत्र गच्छसि तद्राध्य समाजे बुभृतां किल एकाकी कृतवैरैश्च किं विचिन्त्य स्वयंवरे युधाचित् दन्तु कामस्त्वां समेष्यति महीपतिः
न ते अन्योस्ति सहायश्च तस्मान् मा व्रजपुत्रक एकपुत्रातिदीनास्मि तवाधारा निराश्रया नार्हसि त्वं महाभाग निराशां कर्तुमध्यमां पिता मे निहतो येन सोऽपि तत्र गतो नृपः एकाकिनं गतं तत्र युधा जित्वां हनिष्यति सुदर्शन उवाच भवितव्यं भवद्येव नात्र कार्या विचारणा आदेशा च जगन्मातुः गच्छाम्यत् स्वयंवरे महाशोकं कुरु कल्याणी क्षत्रियासि वराननेन भीपेमि प्रसादेन भगवत्या निरन्तरं व्यासोवाच इत्युक्त्वा रथमारुह्य गन्तुकामं सुदर्शनं दृष्ट्वा मनोरमा पुत्रम् आशीभिर्चान्वमोदयत् अग्रतस्तेऽम्बिका पातु पार्वती पातु पृष्ठतः वाराहि विषमे मार्गे दुर्गा दुर्गेषु कर्हिचित् कालिका कलहे घोरे पातु त्वां परमेश्वरी मण्डपे तत्र मातङ्गी तथा सौम्या स्वयंवरे भवानी भूपबध्येतु पातु वां भवमोचने गिरिजा गिरिदुर्गेषु चामुण्डा चत्वरेषु च कामगा काननेष्वेवं रक्षतु त्वां सनातने विवादे वैष्णवी शक्तिरवत् अवता त्वां रकोत्वः भैरवी चरणे सौम्य शत्रूणां वै समागमे सर्वदा सर्वदेशेषु पातु त्वां भुवनेश्वरी महामाया जगद्धात्री सच्चिदानन्दरूपिणी व्यासोवाच इत्युक्त्वा तं तदा माता वेपमाना पयाकुला उवाचाहं त्वया सार्धम् आगमिष्यामि सर्वथा निमिषार्धं विना त्वां वै नाहं स्थातुमिहोत्सहे सहैव नयमां वत्स यत्र ते गमने मतिः इत्युक्त्वा निःसृता माता दात्रेयी संयुता तदा विप्रैर्दत्ता शिशः सर्वे निर्ययुर्हर्षसंयुधाः वाराणस्यां ततः प्राप्तो रथेनैकेन राघवः ज्ञातसुबाहुना तत्र पूजितश्चार्हणादिभिः निवेशार्थं गृहं दत्तमन्नपानादिकं तथा सेवकं समनुज्ञाप्य परिचर्यार्थमेव च मिलिता त्वतराजानो नानादेशाधिपः किल युधाजितपि सम्प्राप्तो दौहित्रेण समन्वितः करुषाधिपतिश्चैव तथा मत्रेश्वरो नृपः सिन्धुराज तथा वीरो योद्धा माहिष्मतीपतिः पाञ्चालपर्वतीयश्च कामरूपोऽति वीर्यवान् कर्णाटकचोलदेशीयो वैदर्भश्च महाबलः अक्षौहिणी त्रिषि षष्टिश्च मिलिता संख्यया तदा वेष्टिता नगरी सा तु सैन्यैः सर्वत्र संस्थितैः एते चान्ये च बहवः स्वयंवरदिदृक्षया मिलिता तत्र राजोनो वरवारणसंयुताः अन्योन्नं नृपपुत्रास्त इत्युचुर्मिलितास्तदा सुदर्शनो नृपसुतो गतोऽस्ति निराकुलः एकाकी रथमारुह्य मात्रा सह महामतिः विवाहार्थमिहायातः काकुत्स्थः किन्नु साम्प्रतम् एतान् राजसुतां त्यक्त्वा स सैन्यान् सायुधानत किमेनं राजपुत्री सा वरिष्यति महाभुजम् युधाजिदत राजेशस्तानुवाच महीपतिनहमेनं हनिष्यामि कन्यार्थे नात्र संशयः केरलाधिपतिः प्राह तं तदा नीतिसत्तमः नात्र युद्धं प्रकर्तव्यं राजन्निच्छा स्वयंवरे फलेन हरणं नास्ति नात्र शुल्कः स्वयंवरः कन्येश्च यात्र वर्णं विवादः कीदृशस्त्विहः अन्यायेन त्वया पूर्वम् असौ राज्यात् प्रवासितः दौहित्रायार्पितं राज्यं बलवन् नृपसत्तम काकुत्स्थोऽयं महाभाग कोसलाधिपते सुतः कथमेनं राजपुत्रं हनिष्यसि निरागसम् लप्स्यसे तत्फलं नूनम् अनयस्य नृपोत्तम शास्तास्ति कच्चिदायुष्मन् गतोऽस्य जगत्पतिः धर्मो जयति नाधर्मः सत्यं जयति नानृतं मानयं कुरु राजेन्द्र त्यज पापमतिं किल दौहित्रस्तव सम्प्राप्तः सोऽपि रूपसमन्वितः राज्ययुक्तस्तथा श्रीमान् कथं तं न वरिष्यति अन्ये राजसुता कामं वर्तन्ते बलवत्तराः कन्या स्वयंवरे कन्या स्वीकरिष्यति साम्प्रतं वृते तथा विवादः
प्रवदन्तु महे भुजः परस्परं विरोधोऽत्र न कर्तव्यो विजानता इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्रयां संहितायां तृतीयस्कन्धे राजसंवादवर्णनं नाम एकोनविंशोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।